ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः कल्यतां मम कुरुष्वतावतीं कल्यते भवधुपासनं यया स्पष्टमष्टविधयो गचर्यया पुष्टया शु ब्रह्मचर्यदृढदाधिभिर्यमैराप्लवादिनियमैश्च पाविता कुर्महे दृढममी सुखासनं पङ्गजाद्यमभिवा भवत्परां तारमन्दरनुचिन्त्यसन्धतं प्राणवायुमभियम्य निर्मला इन्द्रियाणि विषया ततापहृत्यास्महे भवदुपासनोन्मुखा अस्फुडेव भूषिते प्रयत्नतो दारयेमधिषणां मुहुर्मुहुर्तेन तेन द्रधामुद्वहेम भवदङ्कृचिन्दका विस्फुटावयवभेदसुन्दरं त्वत्त्वपुस्सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यायतां सगलमूर्तिमीदृशीमुन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्धरं भासते तत्समास्वधनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायका आश्रिता पुनरतः महिजधारणादिकम् इत्थमभ्यसननिर्भरो लसत्वत्परात्मसुगकल्पितोत्सवा मुक्तभक्तकुलमौलितां गदा सञ्जरेमशुघनारदादिवत् त्वत्समादिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं सुषुम्नयाशनैः लिङ्गदेहमपि सन्ध्यजन्नतो लीयते त्वयि परे निराग्रह मूर्धद सार्धमेव करणैर्निरीयते अग्निवासरवळर्षपक्षघैरुत्तरायणजुषा च देवतै प्रापितो भवत्परो मोधवान्ध्रुवपदान्दमीयते आस्तितोदमहरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तथा वेदसपदमधपुरैव वा तत्र वा तव पदेधवा स्वेच्छया खलु पुरा विमुच्यते तस्य च क्षिदिपयो महो निलद्यो महत्प्रकृतिसप्तकावृति तत्तदात्मगदयाविशन् सुखी यादि ते पदमनावृतं विभो अर्चिरादिगदिमीदृशीं व्रजन् विच्छुदिं न भजदे जगत्पदे सच्चिदात्मगभवद्गुणोदयानुच्चरन्दमनिलेश पाहि माम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द